श्रीगुरुभ्यो नमः। अयि भो मान्याः सनातनधर्मावलम्बिनो महाजनाः, सुखं मे भूयात् दुःखम् अनागपि मा भूत् इति कामयन्ते समेऽपि। परन्तु धनादि लौकिकसाधनेन यत् सुखं जायते तदनित्यम् इति अपरोक्षमेव समेषाम्। एवं स्थिते विद्याविवेकयुते अस्मिन् मनुष्यजन्मनि निरतिशयसुखरूपं मोक्षं साधयितुं सर्वथा अस्माभिः यत्नः आस्थेयः। मोक्षश्च धर्ममार्गावलम्बिनामेव गम्यं स्थानं न त्वन्येषाम्। किञ्च धर्मो विश्वस्य जगतः प्रतिष्ठा इत्यादि श्रुतयः धर्मस्य चराचर प्रपञ्चस्थितिहेतुत्वं वदन्ति। तादृशो धर्मः वेदैरेव प्रतिपादितः अस्ति। वेदानां रक्षणार्थं तदर्थावगमार्थं च शास्त्राणि च प्रवृत्तानि सन्ति। एवञ्च वेदशास्त्र रक्षणं भवति चेत् सनातनधर्म संरक्षणं, तद्वारा प्रपञ्चरक्षणं, तद्वारा निरतिशय सुखावाप्तिः भवति। वेदशास्त्र संरक्षणं नाम किम् इति चेत् निरन्तरं तदध्ययन अध्यापनादि प्रवर्तनमेव। अस्माकं पूर्वजाः इदं सर्वं मनसि कृत्यैव स्वजीवनं वेदशास्त्र संरक्षणाय समर्पयन्तः महत्या श्रद्धया अध्ययन अध्यापनादि कर्मनिरताः भूत्वा वेदशास्त्र परम्परां परिपालयामासुः। एतादृश परम्परयैव अधुना अस्माभिः वेदशास्त्राणि उपलब्धानि सन्ति। एवम् उपलब्धानां येषाम् अविकलम् अनुवर्तनम् अस्माकं कर्तव्यमस्ति। एतादृशे कालेपि गुरुकृपया अस्माकं भाग्यवशाच्च पाठशाला स्थापनद्वारा गुरुकुलपद्धत्या शुद्धसम्प्रदायानुसारं पाठप्रवचनादिकं प्रवर्तयितुं केचन महाजनाः बद्धपरिकराः सन्ति इत्येव विशेषः। एतादृशेषु अत्यन्तविरलेषु अन्यतमाः इमे ब्रह्मश्री पंडित उद्देश्यशास्त्री महाभागाः श्री शारदाचन्द्रमौलीश्वरयोः, श्री दक्षिणाम्नाय शृंगेरी शारदापीठाधीश्वराणां जगद्गुरु श्री श्री भारतीतीर्थ महासन्निधान श्रीचरणानां तत्करकमलसञ्जातानां श्री विधुशेखर भारती महास्वामिनां च अनुग्रह विशेषेण श्रुतिशंकर वेदपाठशालां प्रारिप्सवः श्रीमत्पराभवसंवत्सरस्य चैत्रपूर्णिमायां बुधवासरे आधारशिलान्यासं भूमिपूजाञ्च विधास्यन्ति इति तु समेषां प्रमोदस्थानम्। छत्तीसगढ़-राज्ये बेमेतरा-मण्डले उसलापुर ग्रामे सम्पत्स्यमाने अस्मिन् समारोहे समेऽपि भागिनो भूत्वा पुनः पाठशालायाः अस्याः निर्माणेऽपि सकलविधसौकर्यं प्रकल्प्य सनातनधर्मरक्षणकार्ये सहयोगं विदधतु इति सप्रश्रयं निवेदयामि।